क्लेशनिवर्तिनी गुरुकटाक्षस्वरूपिण मनसा चिन्तये मृतभाषाविलासिनी मन्थराक्षरमयीम् देवी गमनस्तापा मम सर्वदा

पद्मि पद पदस्ते पद्म पद्मये विश्व प्रिय विष्णुनोरगोले दल पाद पदम वैसन्नी नायाम्यहम अभूतिमस मृदि ने कुदे ग्रहांध्चारा दुरा दशा नृत्यपोषा गे ईश्वरे कुंसर्वूता हे त्रीणी सुवर्णत स्रजा चन्द्राम् हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्याम् हिरण्यम् विन्देयम्